श्री गुरुभ्यो नमः। समन्वयाधिकरणस्य आरम्भाय उपोद्घाततया पूर्वपक्षः क्रियमाणः अस्ति। तत्र भाट्टमीमांसकरीत्या प्रथमतः पूर्वपक्षः, अनन्तरं प्राभाकरमीमांसकरीत्या पूर्वपक्षः इति एवं विभागः अस्ति। इत्युक्ते समन्वयाधिकरणे अपि वर्णकद्वयम् इति व्यवहारः, वर्णकद्वयम् इत्येव। तत्र आद्यवर्णके भाट्टमीमांसकरीत्या पूर्वपक्षः, तस्य समाधानम्, अनन्तरं प्राभाकरमतरीत्या पूर्वपक्षः, अनन्तरं समाधानम् इति एवं साम्प्रदायिकाः वदन्ति। परन्तु तत्र किञ्चित् ज्ञातव्यं। भाट्टमीमांसकरीत्या पूर्वपक्षः इत्युक्ते भाट्टमीमांसकानां रीतिम् अनुसृत्य कश्चित् यदि पूर्वपक्षं कुर्यात् तर्हि एवं पूर्वपक्षो भवति इति अभिप्रायः। इत्युक्ते भाट्टेन एवं कश्चन पूर्वपक्षः कृतः इति नास्ति। भाट्टमतरीत्या इत्युक्ते भाट्टग्रन्थे एवं रीत्या कश्चन पूर्वपक्षः इत्युक्ते तेषां मतम् एवमस्ति, एतत् किमपि नास्ति। इदानीम् अत्र यत् चिन्त्यते, अत्र वेदान्तवाक्यानां क्रियापरत्वाभावात् प्रामाण्यं नास्ति, अर्थवादतुल्यत्वमेव इत्यादि रीत्या मीमांसकैः उच्यते इति प्रचारं कुर्वन्ति। परन्तु मीमांसकैः तथा उक्तं वा इत्युक्ते कुत्र उक्तम् इति आलोचनीयं। कदाचित् एवं चिन्तयितुं शक्यते, केचन मीमांसकाः तथा उक्तवन्तः स्युः, तावदेव। सूत्रे एवं किमपि न पृष्टं केनापि। इदमपि सूत्रम् आम्नायस्य क्रियार्थत्वात् आनर्थक्यम् अतदर्थानां तस्माद् अनित्यम् उच्यते इत्यस्ति किल। तत्सर्वमपि तादृशसिद्धान्तोपि मीमांसकानां सिद्धान्तो वा न वा इत्युक्ते मीमांसकानां सिद्धान्त एव। तर्हि जातं वेदान्तानां क्रियापरत्वं नास्ति, तर्हि अप्रामाण्यम् इत्येव आगतम्। इत्युक्ते तथा न। मीमांसा इत्युक्ते पूर्वमीमांसा सा धर्ममीमांसा भवति, अथातो धर्मजिज्ञासा इति आरब्धं शास्त्रं। तस्मात् धर्मविधायकेषु वाक्येषु तथा इत्येव। तावदेव मीमांसकैः वक्तव्यमस्ति। तत्रैव सूत्रस्य तात्पर्यं च एतद् भगवत्पादा एव स्वयम् अग्रे वर्णयिष्यन्ति। एवञ्च वेदान्तविरोधि किमपि मीमांसकैः वक्तव्यमेव इति किमपि नास्ति किल। तथा कोऽपि निर्बन्धः अस्ति वा? तर्हि मीमांसकानां यानि सूत्राणि, जैमिनेः यानि सूत्राणि, तानि सूत्राणि कर्मविधिवाक्येषु न्यायनिर्णयाय प्रयुक्तानि, तत्र योजनीयानि, तावदेव। एवञ्च कर्मकाण्डे इयं स्थितिः अस्ति एव। कर्मकाण्डे क्रियाविधिशेषत्वं वक्तव्यम् अन्येषां। क्रियाविधायकानामेव साक्षात् प्रामाण्यं वक्तव्यम्, अन्येषां सर्वेषां तत् शेषत्वेन प्रामाण्यं वक्तव्यं, न तु स्वातन्त्र्येण। इति तु कर्मकाण्डे अयं नियमः। तं नियमं जैमिनिः सूत्रयति आम्नायस्य क्रियार्थत्वात् इति। केचित्तु किं कुर्वन्ति, तदेव सूत्रं स्वीकृत्य समग्रे वेदभागे वेदान्तवाक्येष्वपि उपनिषद्वाक्येष्वपि यदि योजयन्ति मीमांसकं मन्याः, तेषाम् अयं प्रश्नो भवति इत्येव। एवञ्च तथा ग्रन्थे कुत्रचित् अनूद्यखण्डितं पश्चात् कुत्रचित् दृश्यते, परन्तु तत् तात्पर्येण न इत्येव। पूर्वं तु परममूलं पश्यामश्चेत् मीमांसायाः सूत्रमेव खलु। इदानीं विद्यमानेषु ग्रन्थेषु सूत्रं परममूलं वर्तते, ततः भाष्यं वर्तते। तत्र अर्थवादाधिकरणे इमानि सूत्राणि भवन्ति, परन्तु अर्थवादाधिकरणे वेदान्तस्य विमर्शः कोऽपि न कृतः। अर्थवादाधिकरणे कानिचित् अर्थवादवाक्यानि उदाहृत्य विचार्यन्ते किल। तत्र वायुर्वै क्षेपिष्ठा देवता इत्यादि वाक्यानि उदाहृत्य एतेषां वाक्यानां प्रामाण्यं नास्ति, कुतः क्रियाबोधकत्वाभावात् इति पूर्वपक्षं कृत्वा
सिद्धान्तः कृतः। यद्यपि साक्षात् क्रियाबोधकत्वं नास्ति तथापि परम्परया क्रियाविधिवाक्येन अन्वयं सम्पाद्य एतेषां प्रामाण्यम् उपपादयितुं शक्यते इति सिद्धान्तश्च कृतः। समाप्तम्। अर्थवादाधिकरणस्य स्वरूपं तत्र समाप्तम्। एतेन वेदान्तवाक्यान्यपि व्याख्यातानि इति तत्र नोच्यते। यदि जैमिनेः वा भाष्यकारस्य वा जैमिनेः भाष्यकारस्य इत्युक्ते शाबरभाष्यस्य शबरस्वामिनः पूर्वमीमांसायाः भाष्यं यः कृतवान् तस्य वा एवं मतं यदि स्यात् नाम वेदान्तवाक्यानां प्रामाण्यं नास्ति तेषां ब्रह्मबोधकत्वं न भवति अर्थवादत्वमेव इति वस्तुतः यदि जैमिनेः आशयः स्यात् अथवा शबरस्वामिनः वा आशयः स्यात् तर्हि तत्र लेखनीयं खलु एतेन वेदान्तवाक्यान्यपि अर्थवादत्वेन व्याख्यातानि इति किञ्चित् वेदान्तवाक्यं प्रदर्श्य एवं कर्तव्यं किल। ज्ञानम् अपेक्षते इति स्वीक्रियते। तदपि मुक्तिः ज्ञानात् भवति वा अन्येन भवति वा इत्यादिकं सूत्रेषु न विचार्यते। एवम् आम् एवं समग्रवेदो न विषयः, कर्मकाण्डभागः विषयः। अङ्गीकर्तव्यमेव भवति। अत एव मया उक्तं परममूलं दृष्ट्वा इदं सर्वं न आलोचयितुं शक्यते। इदानीं मीमांसकमतम् इति किञ्चित् प्रचलति किल, प्रचलति। तत्सर्वं कुत्र सूत्रे अस्ति? कुत्रापि नास्ति। कुत्र भाष्ये वर्तते? कुत्रापि नास्ति। मोक्षः न अङ्गीक्रियते इति कुत्रचित् भाष्ये अस्ति वा? कथं लभ्यते इति तदेव आम्नायस्य क्रियार्थत्वात् इति सूत्रकारेण निर्दिष्टं। तर्हि सकलस्य वेदस्य इति अर्थस्तु आपाततः प्रतीयते एव। आम्नायो नाम समग्रो वेदः, सम्यक् तथैव प्रतीयते, परन्तु सा प्रतीतिः तथा न स्वीकर्तव्या इति तदुपरि चिन्त्यते। यद्यपि तथा प्रतीयते परन्तु कर्मकाण्डवाक्याभिप्रायेण तथा उक्तम् इति कश्चित् सङ्कोचः आवश्यक एव। धर्ममीमांसा आरब्धा। अवश्यम् अयं विभागः कर्तव्यः एव खलु, अन्यथा किमर्थं अथातो धर्मजिज्ञासा इति विशिष्य किमर्थम् उक्तम्? अथातः वेदार्थमीमांसा इति कर्तव्यमासीत्। समग्रो वेदभागः विचार्यत्वेन यदि प्रतिज्ञायते जैमिनिना तर्हि केवलं धर्मः इति किमर्थं वक्तव्यम् इति एवं योजयन्ति। तदेव समग्रं धर्ममेव प्रतिपादयति वेदवाक्यम् इति स्वीकृत्य योजनीयम् इति। सम्यक् इत्युक्ते केचन एवमेव प्रवृत्ताः मीमांसकाः, एवमेव प्रवृत्ताः। वस्तुगतिस्तु तथा नास्ति इति, वस्तुस्थितिः तथा नास्ति। मीमांसकाः केचन तथा स्वीकृतवन्तः। कथं? जैमिनिः समग्रं वेदार्थं निरूपयितुमेव सूत्राणि कृतवान्। तथा च धर्मः वेदार्थः इत्येव, यद्यपि धर्मशब्दः प्रयुक्तः तेन, परन्तु समग्रो वेदार्थः तत्र विवक्षितः। समग्रस्य वेदस्य केवलं धर्मबोधने एव तात्पर्यम्। एवञ्च कर्मकाण्डं ज्ञानकाण्डम् इति विभागे एव नापेक्ष्यते इति रीत्या मीमांसकानां जैमिनेर्मतम् इति उद्भाव्य केचन मीमांसकाः प्रवृत्ताः। ते तथा उक्तवन्तः स्युः, तदादाय पूर्वपक्षः इति कर्तुं शक्यते, तावदेव। सूत्रारूढम् इति साक्षात् नास्ति इति वदामि। सूत्रस्य एवं तात्पर्यं मत्वा प्रवृत्तानां केषाञ्चित् मीमांसकानां मतं स्वीकृत्य मीमांसकमतम् इति एकः प्रचारः।
पश्चादपि किञ्चित् तादृशं मीमांसकमतं भगवत्पादानाम् अनन्तरमपि किञ्चित् अनुवृत्तं कियत्पर्यन्तम् इति चेत् दीक्षितेन्द्रियाणां कालपर्यन्तं दीक्षितेन्द्रियाः अप्पय्यदीक्षितेन्द्रियाः यदा समागताः तैः एतादृशविरोधं परिहृत्य कर्ममीमांसा एव इति केवलं तैरेव इदम् उक्तम् इति नास्ति पञ्चपादिकादिष्वपि अयं विभागः अवश्यं कर्तव्यः इति उक्तं पञ्चपादिकादिकम् आरभ्यापि भाष्यस्य साक्षात् व्याख्यानं तत्र अथातो धर्मजिज्ञासा इत्यत्र केवलं कर्मकाण्डवाक्यानां विचार एव प्रतिज्ञायते जैमिनिना समग्रवेदार्थविचारः तत्र न प्रतिज्ञायते उपनिषद्वाक्यानां विचाराय तानि तत्रोक्ताः न्यायाः सर्वात्मना तथैव चक्षुषी निमील्य न योजनीयाः इति अयं विभागः कृतः अन्यथा अथातो वेदार्थजिज्ञासा इत्येव सूत्रीयता समग्रो वेदार्थः विचारणीयत्वेन विवक्षितः स्यात् तस्मात् धर्मः इति किञ्चित् पृथक् विवक्षितमस्ति तद्विधायकानां वाक्यानां विचारायैव जैमिनिः प्रवृत्तः तथैव दृश्यते च तत्र तदपि वक्तव्यं खलु नो चेत् उपनिषद्वाक्यानामपि तत्र गतिः वर्णनीया आसीत् सूत्रकारेण भाष्यकारेण वा उभाभ्यां न क्रियते उपनिषद्वाक्यानि नैव स्पृश्यन्ते तेन किं ज्ञायते तत्रत्यवाक्यान्येव विचार्यन्ते तत् कर्मकाण्डवाक्यान्येव उदाहृत्य विचार्यमाणानि दृश्यन्ते किल तदपि यदा पश्यामः तर्हि धर्ममीमांसा एव इति अयं विभागः अवश्यं कर्तव्यः इति पञ्चपादिकाम् आरभ्य इति किमर्थं भगवत्पादैरेव उक्तं अन्ते आम्नायस्य क्रियार्थत्वादिति सूत्रं कर्मकाण्डाभिप्रायम् इति व्याख्यानं कुर्वन्ति अन्ते तत् किमर्थं कर्तव्यं मीमांसकैः अन्यथा उच्यते तद् उपेक्षणीयम् इति खलु वक्तव्यं मीमांसकैः भ्रान्त्या वेदान्तवाक्यानां केवलम् अर्थवादत्वमेव इति उच्यते तेषां क्रियाविधिशेषत्वं वक्तव्यमिति मीमांसकाः वदन्ति जैमिनिः वदति जैमिनेः मतम् अप्रामाणिकम् इति किल त्यक्तव्यम् इति किल भाष्यकारैः वक्तव्यमासीत् परन्तु तथा न क्रियते तस्य सूत्रस्य अयम् अभिप्रायो नास्ति इति अन्ते वर्णयन्ति तथा च किम् आगतं जैमिनेः मतम् इति न चिन्तयन्तु जैमिनेः मतम् अन्यथा गृहीत्वा प्रवृत्तानां मीमांसकानाम् इयं भ्रान्तिः मीमांसारीत्या वेदान्तवाक्यानामपि चिन्तनं कर्तव्यम् इति ये चिन्तयन्ति तेषाम् इयं भ्रान्तिः सा भ्रान्तिः त्यक्तव्या एवं नास्ति इत्येव इदानीं लभ्यते इदं मनसि निधाय पठनीयं मीमांसकैः मीमांसकमतम् इति तथैव प्रचारः इदानीमपि सत्यं परन्तु सर्वं तैरेव तेषां काले एव एतत् मीमांसकमतमेव न इति उपेक्षितमस्ति तथापि सा परम्परा प्रचलति तावदेव अस्तु कथं पुनर्ब्रह्मणः शास्त्रप्रमाणकत्वम् उच्यते यावता आम्नायस्य क्रियार्थत्वाद् अनर्थक्यमतदर्थानाम् इति क्रियापरत्वं शास्त्रस्य प्रदर्शितम् अतो वेदान्तानाम् अनर्थक्यम् अक्रियार्थत्वात् कर्तृदेवतादिप्रकाशनार्थत्वेन वा क्रियाविधिशेषत्वम् इति प्रथमतः वेदान्तानाम् अनर्थक्यमेव इति पूर्वपक्षः कृतः अथवा अनर्थक्यं सर्वथा वैयर्थ्यम् इति न वक्तव्यं यतः स्वाध्यायोऽध्येतव्यः इति विधिना वेदान्तवाक्यानामपि अध्ययनं कर्तव्यत्वेन चोदितमस्ति स्वाध्यायोऽध्येतव्यः इति विधिः प्रयोजनवदर्थज्ञानोद्देशेन अध्ययनं बोधयति तर्हि एतेषां वेदान्तवाक्यानां प्रयोजनवान् कश्चन अर्थो न स्यात् तर्हि तस्य अध्ययनं कर्तव्यत्वेन न विधीयेत तस्मात् अत्यन्तम् अनर्थक्यम् इति मास्तु अग्रे कर्तृदेवतादिप्रकाशनार्थत्वेन वा क्रियाविधिशेषत्वम् उपासनादि
क्रियान्तरविधानार्थत्वं वा ज्ञातं वा कर्तृदेवतादिप्रकाशनार्थत्वेन वा क्रियाविधिशेषत्वं वेदान्तानां क्रियाविधयस्तु कर्मकाण्डे वर्तन्ते योधिष्ठोमेन स्वर्गकामो विजेता इत्यादयः तत्र अस्य कर्ता कः भवति यजमानः सः आत्मा खलु तस्य आत्मनः स्वरूपं बोधनीयं शरीरातिरिक्तं स्वरूपं बोधनीयं किल आत्मा शरीरापेक्षया अतिरिक्तो यदि न स्यात् तर्हि जन्मान्तरसम्बन्धी आत्मा न भवति शरीरमेव आत्मा चेत् आमुष्मिकफलाय किञ्चित् कर्म न सम्भवति तस्मात् शरीरातिरिक्तः आत्मा समर्थनीयः एवं यदा समर्थ्यते तदा एव सः अधिकारी भवति कर्ता भवति तथा च कर्ता प्रतिपाद्यते इत्युक्ते शरीरातिरिक्तः आत्मा प्रतिपाद्यते सः यज्ञादिकर्ता भवितुमर्हति इति एवं देवता कर्मसम्बन्धिनी देवता काचन प्रतिपाद्यते चेत् प्रतिपाद्यतां कर्तृदेवतादिप्रकाशनार्थत्वेन वा क्रियाविधिशेषत्वम् एवञ्च वेदान्तवाक्यानि आत्मानं प्रतिपादयन्ति अथवा कामपि देवतां प्रतिपादयन्ति तेषां वेदान्तप्रतिपाद्यानां पदार्थानां क्रियाविधौ उपकारः अस्ति किल एवं रीत्या उच्यमाने अस्ति वा न वा तदेव उक्तं तर्हि कर्तृप्रतिपादनं क्रियते इत्युक्तं कर्ता आत्मा एव कर्मणः कर्ता क्रियाविधिशेषत्वं वक्तव्यम् उपासनादिक्रियान्तरविधानार्थत्वं वा एवं वा भवतु वेदान्तवाक्येषु तत्र किं भवति कर्तृदेवतादिप्रकाशनार्थत्वम् इत्युक्तं खलु देवताप्रकाशनम् अत्र क्रियते परन्तु इयं देवता अत्र प्रतिपाद्यमाना देवता तत्र सम्बन्धम् अर्हति वा न सम्बन्धम् अर्हति उत्पत्तिशिष्टदेवतान्तर अवरोधात् इत्युच्यते तर्हि इयमपि देवता अत्र भवतु अत्र केचन काश्चन देवताः प्रतिपाद्यन्ते वेदान्तेषु तत्र उपलभ्यते इन्द्रो वा वरुणो वा किमपि लभ्यते परन्तु कस्य कर्मणः इयं देवता इति वक्तुं न शक्यते तत्र अन्या देवता प्राप्ता किल एवं क्रिया सत्यं तर्हि तत्र न प्रविशति अस्तु तर्हि किं कुर्मः कर्मकाण्डे विहितानां कर्मणां देवता प्रकाश्यते इति मास्तु अत्रैव उपासना विधीयते किल उपासनादिक्रियान्तरविधानार्थं वा उपासनादिक्रियाः स्वातन्त्र्येण उपासनाः अनेकाः अत्र विधीयन्ते उपासनं तु क्रियैव तदर्थं वेदान्तवाक्यानि प्रवृत्तानि सम्यगस्ति तर्हि उपासनाविधानं नाम कर्मविधानमेव मानसं कर्म तावदेव कायिकप्रधानं न भवति मानसं कर्म भवति तावदेव कर्म इव अतः इति कृत्वा कर्मविधानमेव अत्रापि क्रियते इति योजयामः तत्र प्रश्नः भवति किमर्थम् एवं यत्नः ब्रह्मप्रतिपादनं क्रियते इत्येव उच्यताम् ब्रह्मैव प्रतिपाद्यते इति किमर्थं न वक्तव्यम् इत्युक्ते कारणं वदति न हि परिनिष्ठितवस्तुप्रतिपादनं सम्भवति प्रत्यक्षादिविषयत्वात् परिनिष्ठितवस्तुनः इति परिनिष्ठितं वस्तु सिद्धं वस्तु सिद्धस्य वस्तुनः प्रतिपादनं न सम्भवति इत्युक्ते कोऽर्थः सिद्धस्य वस्तुनः प्रतिपादनम् अयं घटः इति प्रतिपादयितुं न शक्यते वा अहं पश्यन्तु अहं भवन्तं दृष्ट्वा वदामि इदं पुस्तकं प्रतिपादनं जातं खलु न जातं किमर्थं भवतः झटिति आशङ्का भवति किमर्थम् इदम् उच्यते मया दृश्यते खलु एवं भवति किल निराकाङ्क्षं प्रतिपादनं न भवति मानान्तरेण ज्ञातुं योग्यं वस्तु किमर्थम् उपदिश्यते तर्हि अवश्यं
इदं पुस्तकम् इति बोधयितुं न स्यात्, तदानया इति वा नया इति वा किञ्चित् योजनीयं तत्र भवेत्। क्रियाविधिः विवक्षितः, तत् शेषतया प्रतिपादनं सम्भवति। काचन क्रिया तत्र अवश्यं विवक्षिता भवति, सा तदर्थं तदङ्गतया पुस्तकं प्रतिपादयितुं शक्यते, सिद्धं वस्तु इत्येव, न तु केवलं वस्तुप्रतिपादनं ब्रह्मस्वरूपं प्रतिपाद्यते वेदान्तेषु। तत् किमर्थम् इत्युक्ते ब्रह्मस्वरूपज्ञानायैव इति किल वेदान्तिनः वदन्ति। अस्तु, ब्रह्मस्वरूपं ज्ञात्वा किं कर्तव्यं? किमपि कर्तव्यं नास्ति इत्युक्ते तत् प्रतिपादनं विफलमेव इति प्रष्टुः आशयः। न हि परिनिष्ठितवस्तुप्रतिपादनं सम्भवति प्रत्यक्षादिविषयत्वात् परिनिष्ठितवस्तुनः। मानान्तरेणापि अवगन्तुं शक्यते चेत् किमर्थं तद् वेदेन प्रतिपादनीयं? वेदस्य वैयर्थ्यं भविष्यति, प्रयोजनवदर्थप्रतिपादकत्वं वक्तव्यं तन्न स्यात्। तत्प्रतिपादने च हेयोपादेयरहिते पुरुषार्थाभावात् इति। आत्मस्वरूपं केवलम् आत्मस्वरूपं प्रतिपाद्यते चेत् आत्मस्वरूपं हेयं न भवति, उपादेयमपि न भवति। स्वरूपात् भिन्नं किल वस्तु हेयं वा उपादेयं वा भवति। इदं तु हेयमपि नास्ति उपादेयमपि नास्ति, स्वरूपत्वात् तस्य प्रतिपादनं न सम्भवति। एतदर्थमेव मया उक्तम्, अत्र पुस्तकमस्ति, इदं पुस्तकम् इति मया प्रतिपाद्यते चेत् झटिति भवान् किं चिन्तयेत्? तत् स्वीकर्तव्यम् इति वा, हेयं त्यक्तव्यम् अथवा स्वीकर्तव्यम् इति किञ्चित् तत्र योजनीयं। तद् योजयितुं शक्यते चेत् तत् प्रतिपादनं सम्भवति। यदि किमपि योजयितुं न शक्यते, हेयत्वेन वा प्रतिपादनीयम् अथवा हानार्थं प्रतिपादनीयम् अथवा उपादानार्थं प्रतिपादनीयम्। एतद्वयमपि यत्र न सम्भवति तादृशस्य वस्तुनः स्वरूपप्रतिपादनं व्यर्थमेव। पुरुषार्थाभावात् अत एव सोरोदीत् इत्येवमादीनाम् आनर्थक्यं मा भूत् इति विधिना त्वेकवाक्यत्वात् स्तुत्यर्थेन विधीनां स्युः इति स्थावकत्वेन अर्थवत्वमुक्तम्। अर्थवादवाक्यानि भवन्ति। सोरोदीत् यदरोदीत् तद् रुद्रस्य रुद्रत्वम् इति एकः सन्दर्भः। एकं वाक्यं न, अनेकानि वाक्यानि। वेदे कथा आयाति अग्निदेवस्य विषये इदमस्ति। रुद्रः इति उच्यते, परन्तु रुद्रः परमशिवः न, अग्निः। समग्रः सन्दर्भः ज्ञायते वा? इदानीं तावद् विचारः नापेक्षते। तत्र एकः सन्दर्भः आगतः, अग्निदेवः युद्धकाले अन्ये देवाः तदीयं वस्तु अग्निदेवस्य सकाशे दत्वा युद्धार्थं गताः। अग्निदेवस्तु किं कृतवान्? तत् स्वकीयं स्वीकृत्य अन्येषां देवानां वस्तु अपहृत्य पलायितवान्। युद्धं परिसमाप्य आगतः अन्ये देवाः, तदा अग्निदेवः तत्र न दृश्यते। कुत्र इति अन्विष्य तैः सः गृहीत्वा ताडितः। तदा सः रोदनं कृतवान्। तदा यदा रोदनं कृतवान् तदानीं तस्य अश्रूणि रजतरूपेण तद् रजतम् अभूत्। अतः एवम् अग्निदेवस्य नेत्रात् पतितानि जलबिन्दवः पतिताः, ते एव तत्र एतद्रूपेण रजतरूपेण परिणताः भवन्ति। तत् समीचीनं न भवति, अतः रजतं न देयम् इति कथायां तात्पर्यमेव नास्ति। एवं यदि एवं रजतं दद्यात् तस्य संवत्सरपर्यन्तं गृहे सर्वेषां रोदनं भविष्यति। तस्मात् रजतं न देयम् इति। इदं किमपि वास्तविकं नास्ति, काल्पनिकं।
तत्र रजतं न देयम् इत्यत्रैव तात्पर्यं तदर्थम् एका कथा उच्यते अयं सर्वोपि ग्रन्थभागः इदानीम् अर्थवादः इत्युच्यते रजतं न देयम् इति निषेधः क्रियते किल तर्हि तस्य अप्राशस्त्यं बोधनीयं तदर्थम् एका कथा उच्यते एवं सोरोदीति इत्येवमादीनाम् आनर्थक्यं मा भूत् यदि अर्थवादविधया निषेध्यस्य निन्दामुपस्थाप्य निषेधवाक्येन सह एकवाक्यता नोच्येत तर्हि एतेषां वाक्यानां वैयर्थ्यमेव भवति किम् इदानीं बालान् सन्तोषयितुं वयं कथां वदामः खलु तद्वत् वेदः कथां श्रावयति इति उक्त्वा समापनीयं वा तथा नास्ति तथा वेदस्य उद्यमः नास्ति काव्यं नास्ति इदं तस्मात् किं कर्तव्यम् आनर्थक्यं वारयितुं स्थावकत्वेन अर्थवत्वमुक्तं मन्त्राणामपि एवमेव इषेत्वा इत्यादीनां क्रिया तत्साधनाभिधायित्वेन कर्मसमवायित्वमुक्तम् इषेत्वेति छिनत्ति इति योजयित्वा छेदनक्रियायां तस्य विनियोगः कृतः अन्यथा तत्र तत् प्रतिपादनं वर्तते किञ्चित् कर्मसम्बन्धि किमपि प्रतिपादयति तत् प्रतिपादनं किमर्थं कर्मानुष्ठानाय इति न वक्तव्यं यतः कर्मानुष्ठानं तु ब्राह्मणवाक्येन विहितं पुनः मन्त्रवाक्येन तत्स्वरूपं कर्म द्रव्यदेवतादिकं किमर्थं प्रतिपाद्यते मन्त्रवाक्येन इति पृष्टे मन्त्राणां क्रियासमवेदार्थस्मारकत्वम् इति लक्षणमुच्यते किल क्रियाकाले तेषां मन्त्राणाम् उच्चारणं कर्तव्यम् उच्चारणे क्रियमाणे कर्तव्यार्थस्य स्मरणं भवति अदृष्टञ्च भवति इत्येवं दृष्टादृष्टप्रयोजनाः मन्त्राः एवं तथा च मन्त्रवाक्यानां को विशेषः स्वरूपेणैव कर्मणि विनियोगः स्वरूपेण विनियोगो नाम तानि मन्त्रवाक्यानि उच्यन्ते प्रयोगकाले अर्थवादवाक्यं तु वक्तव्यमिति नास्ति इदानीं याज्ञिकाः वदन्ति परन्तु तत् कर्माङ्गं न तत् केवलं प्ररोचनाय तद् अयुक्तमिति न तत् तथा शिष्टाचारः वर्तते खलु सः अयुक्तः इति न यतोहि अर्थवादवाक्यैः यदा प्राशस्त्यं बोध्यते तत् प्राशस्त्यज्ञानं विनापि कर्मानुष्ठानं भवति किल पुनः वैयर्थ्यमेव आपतितम् इदं प्रशस्तम् इति ज्ञायते चेत् सम्यक् परन्तु तद् न ज्ञायते चेदपि विधौ यस्य श्रद्धा वर्तते सः करिष्यति न करिष्यति इति नास्ति तर्हि प्राशस्त्यबोधनमपि व्यर्थम् इति जातं पुनः प्राशस्त्यबोधनं क्रियते इत्युक्ते किमर्थं प्राशस्त्यं बोधनीयं विधिना प्राशस्त्यं न अवगन्तुं शक्यते वा किमिदं प्राशस्त्यम् इत्यादि विचारः कृतः किमिदं प्राशस्त्यम् अप्राशस्त्यं वा कर्मणः बहुविच तत्र लक्षणपरिष्कारादिकं पर्यालोच्य प्राशस्त्यं नाम इदमेव इति वक्तव्यं किल कर्मणः प्राशस्त्यं तर्हि एव पृच्छति पश्यतु विधिं श्रुत्वा यस्य कर्मणि प्रवृत्तिर्न जाता मास्तु तथापि न जाता ततोपि तस्य किञ्चित् अधिकम् उक्त्वा प्रवर्तनाय प्राशस्त्यम् इति उच्यते अहं पृच्छामि विधिं श्रुत्वा प्रवृत्ति कुतः न जाता यस्य न जाता इत्युच्यते कुतो न जाता इति पृष्टे कुतो विश्वासो नास्ति अपौरुषेयत्वे शङ्का अस्ति वा तर्हि तत्रैव यतनीयं यदि वेदवाक्ये विश्वासो नास्ति तर्हि विश्वासस्य प्रतिबन्धकं किम् इत्यत्र तत्र विचारः कर्तव्यः प्ररोचने कृते प्रवर्तते इति कथं तत् निरूपणे क्लेशो वर्तते विधिवाक्यं श्रुत्वा अप्रवर्तमानस्य प्ररोचनं श्रुत्वा कथं प्रवृत्तिर्जाता इत्युक्ते तन्निरूपणे शास्त्ररीत्या निरूपणे कश्चन क्लेशः एव अस्ति तथापि लोकरीत्या इदम् अङ्गीक्रियते भवदुक्तरीत्या एव कुतः एतत् वक्तुं न शक्यते कश्चित्तु एवं वर्तते दृश्यते प्ररोचने कृते प्रवर्तमानः दृश्यते विधिं श्रुत्वा न प्रवर्तते पठ इत्युक्तं न प्रवृत्तं किञ्चित् प्ररोचनं कृतं तदानीं प्रवर्तमानः दृश्यते पठने एवं
सर्वेषां प्रवृत्तिः एवं लोके दृश्यते तावन्मात्रेण तस्य उपयोगः इति वक्तव्यं भवति परन्तु एतावतापि अवच्छेदकावच्छेदेन तस्य उपयोगो नास्ति इत्येव खलु आगतम् अर्थवादवाक्यं पश्यन्तु अर्थवादवाक्यं फलमेव प्रतिपादयति यदि कस्यचित् भ्रान्तिः स्यात् तर्हि तत् शास्त्रार्थं न जानाति इत्येव इदं फलपरं न इति शास्त्रानुसारेण निर्णीतं केवलं कथा उच्यते अत्र किमपि तात्पर्यं नास्ति मुख्यार्थे तात्पर्यं नास्त्येव इत्यपि शास्त्रानुसारेण निश्चितं चेत् कथं तत् श्रुत्वा तस्य प्रयोजनं भवति पुनः प्राशस्त्यमेव बोधयति प्राशस्त्यं बोधयति प्राशस्त्यं सर्वान् प्रत्येव बोधयति तस्य उपयोगः अस्ति वा इत्येव विचार्यते बोधस्तु सर्वस्यापि जायते उपयोगः अस्ति वा अवच्छेदकावच्छेदेन कश्चन उपयोगः वक्तव्यः खलु तस्मात् किं कृतम् अन्ततो गत्वा तत्र तदुपरि इदानीं विचारं न निरूपयामि तत्र ग्रन्थेषु द्रष्टव्यं युष्माभिः अर्थवादवाक्यानां कथं नयनम् इति अन्ततो गत्वा प्राशस्त्यं वस्तुगत्या प्राशस्त्यं विधिवाक्यादेव अवगन्तुं शक्यं प्राशस्त्यं नाम बलवदनिष्ठ अनुबन्धित्वम् इति अन्ततो गत्वा निर्णेतव्यम् इत्युक्तं बलवदनिष्ठ अनुबन्धित्वमेव बलवदनिष्ठ अनुबन्धित्वं विधिना एव आक्षेप्तुं शक्यते किल नैयायिकाः विधेरेव अर्थः इति वदन्ति विधिप्रत्ययस्यैव बलवदनिष्ठ अनुबन्धित्वम् इति अर्थः इति वदन्ति मीमांसकास्तु विधिप्रत्ययस्य सः अर्थो नास्ति प्रवर्तना एव अर्थः परन्तु प्रवर्तनया बलवदनिष्ठ अनुबन्धित्वम् आक्षेप्तुं शक्यते किल आक्षेपात् लभ्यः यः अर्थः सः वाच्यार्थो न भवति इति मीमांसकानां रीतिः भवतु आक्षेपः लभ्यते किल किमर्थं तर्हि तत्र इदं वक्तव्यं तत्र अर्थवादानां पुनः उपयोगो नास्ति एवञ्च विधिना आक्षेप्तुं शक्यः अर्थः पुनः अर्थवादेन नापेक्ष्यते इत्येव पर्यवसितं तथापि किं निर्णीतम् इत्युक्ते अर्थवादवाक्यात् प्राशस्त्यं ज्ञात्वा यः अनुतिष्ठति तस्य फले अतिशयो भवति अर्थवादवाक्यं स्मृत्वा यः प्राशस्त्यम् एतादृशं माहात्म्यम् अस्य कर्मणो वर्तते इति अनुसन्धाय यः अनुतिष्ठति तस्य जायमाने फले कश्चित् अतिशयो भवति अयमेव निर्णयः ततो गत्वा कृतः कर्तव्यः आपतितः अन्यः कोऽपि निर्णयो नास्ति एवं सति याज्ञिकानां सः शिष्टाचारः युज्यते ते किं कुर्वन्ति ते जानन्ति तद् जानन्ति वा न वा शास्त्रेषु व्युत्पन्नाश्चेत् जानन्ति इदं तु अर्थवादमात्रम् अत्र इदं सर्वं कर्मणः फलं न तथापि तानि वाक्यानि किञ्चित् स्मृत्वा माहात्म्यम् अनुसन्धाय तादृशमाहात्म्यबुद्धिपूर्वकम् अनुष्ठाने अर्थवादोक्तप्राशस्त्यम् अनुसन्धाय तेन किञ्चित् माहात्म्यं प्रतीयते किल तत्काले तादृशं माहात्म्यम् अनुसन्धाय तस्य अनुष्ठाने फले अतिशयो भवति इति तु मीमांसकैरेव अङ्गीकृतं तस्मात् सः शिष्टाचारः युज्यते एव मन्त्राणां च इषेत्वा इत्यादीनां क्रिया तत्साधनाभिधायित्वेन कर्मसमवायित्वमुक्तं कर्मसम्बन्धित्वमुक्तम् एवञ्च सर्वथा अपि कर्मसम्बन्धं विना कस्यापि वाक्यस्य स्वातन्त्र्येण अर्थोपस्थापनं द्वारा प्रयोजनं न वर्ण्यते नोच्यते न क्वचिदपि वेदवाक्यानां विधिसंस्पर्शमन्तरेण अर्थवत्ता दृष्टा उपपन्ना वा वेदवाक्यानां कुत्रापि विधिसंस्पर्शमन्तरेण विधिसंस्पर्शो नाम विध्यन्वयः विध्यन्वयं विना अर्थवत्ता प्रयोजनवत्ता दृष्टा उपपन्ना वा न भवति नैव दृष्टा च वर्तते न च परिनिष्ठिते वस्तुस्वरूपे विधिः सम्भवति क्रियाविषयत्वाद् विधेः इति इत्युक्ते वेदान्तवाक्यैः ब्रह्मैव विधीयते इत्युच्यताम् एवं न वक्तुं शक्यते ब्रह्म कथं विधातुं शक्यते किं विधातुं शक्यते भोः यत् प्रयत्नसाध्यं तद् विधातुं शक्यते इति वक्तव्यं यत् प्रयत्नेन निष्पादयितुं शक्यं तदेव विधातुं शक्यते ब्रह्म इत्युक्ते सिद्धं वस्तु आत्मस्वरूपमेव इति वदन्ति भवन्तः तर्हि तद् विधातुं न शक्यते
न च परिनिष्ठिते वस्तुस्वरूपे विधिः सम्भवति क्रियाविषयत्वाद् विधेः तस्मात् कर्मापेक्षितकर्तृस्वरूप देवतादिप्रकाशनेन क्रियाविधिशेषत्वं वेदान्तानां कर्मापेक्षितः शरीरातिरिक्तः आत्मा कर्ता कर्तृत्वेन शरीरातिरिक्तः यः आत्मा अवश्यं निरूपणीयः सः वेदान्तवाक्येन निरूप्यते अथवा काचन देवता प्रकाश्यते देवताप्रकाशनेन वा क्रियाविधिशेषत्वं वेदान्तानाम् अत्र देवताप्रकाशनं कर्मापेक्षितदेवताप्रकाशनं कथं सम्भवति इति मया एव प्रश्नम् उद्भाव्य एतत् न सम्भवति इत्युक्तं किल परन्तु किञ्चित् सम्भवति इत्यपि निरूपयितुं शक्यते इत्युक्ते यत्र कर्मणि देवता न श्रुता तत्र इतः देवतायाः स्वीकारो भवतु आपाततः एतत् सम्यक् नास्ति आपाततः मया उच्यते देवताप्रकाशनेन कर्मसम्बन्धि कर्मकाण्डविहितकर्मसम्बन्धि देवता यत्र देवता नोक्ता इतः काचन देवता स्वीकर्तुं शक्यते इति देवताप्रकाशनेन क्रियाविधिशेषत्वं सर्वथापि वेदान्तानां क्रियाविधिशेषत्वमेव इति योजनीयम् इति मीमांसकानाम् आशयः केषाञ्चित् अथ प्रकरणान्तरभयान्नैतदभ्युपगम्यते इति इदम् आपाततः उक्तम् एतावत्पर्यन्तम् एतत् न अभ्युपगन्तुं शक्यते इति मीमांसकाः एव किञ्चित् उपरि विचारं कुर्वन्ति तर्हि तेषामेव अत्र उक्ते पक्षे अनुपपत्तिः स्फुरति किं भवति प्रकरणान्तरं कर्मकाण्डं नाम प्रकरणान्तरं वेदान्तवाक्यानि अन्यत्र वर्तन्ते ज्योतिष्टोमसम्बन्धी किमपि उच्यते इति प्रतीयते वा अत्र तैत्तिरीयोपनिषदि वा ईशावास्योपनिषदि वा ज्योतिष्टोमसम्बन्धि वा किमपि उच्यते दर्शपूर्णमाससम्बन्धि किमपि उच्यते इति न प्रतीयते प्रकरणान्तरमेतत् तस्मात् प्रकरणान्तरे उच्यमानं प्रकरणान्तरस्य कथं सम्बद्धं भवति इति कृत्वा प्रकरणान्तरभयात् नैतदभ्युपगम्यते तथापि स्ववाक्यगत उपासनादिकर्मपरत्वम् इति तथैव अस्तु इदं पूर्वमेव उक्तं तत् पुनः विस्तरेण प्रतिपाद्यते तावदेव एवम् उपासनादि स्ववाक्यगत स्ववाक्यं नाम वेदान्तवाक्यम् उपनिषत्सु अनेकाः उपासनाः विधीयन्ते तर्हि तत्र तेषु मध्ये ब्रह्मोपासनम् एकं भवति तदर्थं ब्रह्मस्वरूपं प्रतिपाद्यते अन्योपासनमपि भवति तदर्थम् अन्याः देवताः प्रतिपाद्यन्ते इति एवञ्च यत्किमपि तत्र सिद्धं वस्तु प्रतिपाद्यते सर्वम् उपासनार्थम् उपासना कुत्र विहिता उपनिषत्सु एव विहिता तस्मात् कर्मकाण्डसम्बन्धी उपदिश्यते इति मास्तु पूर्वमेव उक्तं तस्य व्याख्यानं क्रियते तावदेव स्ववाक्यगत उपासनादिकर्मपरत्वम् उपासना रूपं कर्म अत्रैव विहितं तत्सम्बन्धि यत्किञ्चित् प्रतिपाद्यते इत्यस्तु तस्मात् न ब्रह्मणः शास्त्रयोनित्वम् इति पूर्वपक्षः ब्रह्मणः शास्त्रप्रमाणकत्वं नास्ति इत्युक्ते नित्यशुद्धबुद्धमुक्तस्वभावं ब्रह्म जगत्कारणं ब्रह्म शास्त्रेण प्रतिपाद्यते मोक्षकारणीभूतज्ञानविषयः प्रतिपाद्यते इति न शक्यते नित्यशुद्धबुद्धमुक्तस्वभावं तथा च मोक्षकारणीभूतज्ञानविषयः परमात्मा वेदान्तवाक्येषु प्रतिपाद्यते तस्मात् तादृशे परमात्मनि वेदान्तवाक्यान्येव प्रमाणभूतानि इति वक्तुं न शक्यते इति आक्षेपः तदुपरि आक्षेपो जातः तस्मात् ब्रह्मणः शास्त्रयोनित्वं नास्ति इति द्वितीयवर्णकात् संगतिः शास्त्रयोनित्वं नास्ति इति प्राप्ते उच्यते तत्तु समन्वयात् तु शब्दः पूर्वपक्षव्यावृत्त्यर्थः अयं पूर्वपक्षः नेष्यते इति सूचनाय सूत्रेषु तु शब्दः योज्यते इति सम्प्रदायः अनेन किं भवति इत्युक्ते एकस्मिन् अधिकरणे बहूनि सूत्राणि भवन्ति यत्र भवन्ति तत्र कानिचित् पूर्वपक्षसूत्राणि भवन्ति कानिचित् सिद्धान्तसूत्राणि भवन्ति तर्हि कुतः आरभ्य सिद्धान्तसूत्रम् इत्येतत्
ज्ञातुं शक्यते। तु शब्दो वर्तते चेत् तत् सिद्धान्तसूत्रम् इति एकं तत्र सूचकं लभ्यते। सूत्रकारसम्प्रदायः अयं तु शब्दं घटयित्वा यदा वदति तदा सिद्धान्तसूत्रम् इति प्रायेण एवं दृश्यते। अतः तु शब्दः पूर्वपक्षव्यावृत्त्यर्थः। सूत्रार्थो वर्ण्यते इदानीं तद्ब्रह्म तत्तु समन्वयादित्यस्ति किल, तत्शब्देन प्रथमसूत्रे अथातो ब्रह्मजिज्ञासा इत्यत्र सूत्रे ब्रह्म इति यदुक्तं तत् परामृश्यते। तच्छब्दस्य सर्वनाम्नः पूर्वनिर्दिष्टपरामर्शकत्वात् अथातो ब्रह्मजिज्ञासा इत्यत्र सूत्रे विचार्यत्वेन उक्तं यद् ब्रह्म तत् तु समन्वयात् तत् किं तद् ब्रह्म सर्वज्ञं सर्वशक्ति जगदुत्पत्तिस्थितिलयकारणं वेदान्तशास्त्रादेव अवगम्यते इति साध्यम् अध्यार्तव्यं। तद् ब्रह्म उक्तविधं ब्रह्म लक्षणेन लक्षितं ब्रह्म जन्माद्यस्य यतः इत्यादि लक्षणेन लक्षितम् अर्थात् लब्धं सर्वज्ञत्वादि विशिष्टं यद् ब्रह्म तद् वेदान्तशास्त्रादेव अवगम्यते। कथं समन्वयात् सम्यगन्वयः समन्वयः सम् अन्वयः सम्यगन्वयः समन्वयः सम्यक्त्वं किम् इत्युक्ते तात्पर्यवत्वम् एवञ्च तात्पर्येण अन्वयात् इति सूत्रार्थो लभ्यते। वेदान्तवाक्यानां तत्रैव तात्पर्येण अन्वयात् तदेव भाष्यकाराः लिखन्ति सर्वेषु हि वेदान्तेषु वाक्यानि तात्पर्येण एतस्य अर्थस्य प्रतिपादकत्वेन समनुगतानि इति समानुगतानि तात्पर्येण तत्र समन्वयं प्राप्नुवन्ति सन्ति दृश्यन्ते। सर्वाणि वेदान्तवाक्यानि उपक्रमोपसंहारादि तात्पर्यलिङ्गैः यदा पर्यालोच्यन्ते तर्हि भवदुक्तरीत्या कर्मसम्बन्धी किञ्चित् वस्तु बोधनीयम् इति वेदान्तवाक्यानाम् उद्देश्यम् इति न भाति, किन्तु तद्विलक्षणमेव किञ्चित् स्वरूपं प्रतिपादयितुम् इमानि वेदान्तवाक्यानि प्रवृत्तानि इति उपक्रमोपसंहारादि तात्पर्यलिङ्गेन पर्यालोच्यमाने अवगम्यते। तात्पर्येण एतस्य अर्थस्य प्रतिपादकत्वेन समनुगतानि सदैव सौम्येदमग्र आसीत् एकमेवाद्वितीयम् आत्मा वा इदमेकमेव अग्र आसीत् तदेतद् ब्रह्म अपूर्वमनपरम् अनन्तरमबाह्यम् अयमात्मा ब्रह्म सर्वानुभूः ब्रह्मैवेदम् अमृतं पुरस्तात् इत्यादीनि इति अनेकशाखाभ्यः वाक्यानि उदाहृत्य प्रदर्शितानि। सर्वाणि हि वेदान्तवाक्यानि इत्युक्ते सर्वाणि वेदान्तवाक्यानि इत्यस्य अर्थः कः? सर्वशाखा सर्वेषां वेदानां छान्दोग्यं बृहदारण्यकम् ऐतरेयं मुण्डकं चतुर्णां वेदानाम् उपनिषदः गृहीताः। ततः एकैकं वाक्यं स्वीकृत्य पश्य इति प्रदर्शयन्ति भाष्यकाराः। उपक्रमे सदैव सौम्येदमग्र आसीत् एकमेवाद्वितीयम् इति उपक्रम्य उपसंहारादिकं बहुद्भिरेव पर्यालोच्यमाने तत्र कर्मसम्बन्धिदेवता काचन प्रतिपादिते इति वा किमपि उपासनं विधीयते वा इति न प्रतीयते। वाक्यतात्पर्यपर्यालोचना कर्तव्या प्रथमतः, तदा किं प्रतीयते इति चिन्तनीयं, तदनन्तरं निरूपयिष्यामः इत्येव। एवम् आत्मा वा इदम् एक एव अग्र आसीत् ऐतरेयं तदेतद् ब्रह्म अपूर्वम् अनपरम् अनन्तरम् अबाह्यम् इति बृहदारण्यकम् अयमात्मा ब्रह्म सर्वानुभूः इत्यपि तत्रैव ब्रह्मैवेदम् अमृतं पुरस्तात् मुण्डकोपनिषत् एवं रूपेण ब्रह्मप्रतिपादनं दृश्यते। पृथक् वाक्यमेव न च तद्गतानां पदानां ब्रह्मस्वरूपविषये निश्चिते समन्वये अवगम्यमाने ब्रह्मस्वरूपविषये निश्चिते समन्वये अवगम्यमाने अर्थान्तरकल्पनायुक्ता श्रुतहान्यश्रुतकल्पना प्रसंगात् स्पष्टं किल। तद्गतानां पदानां ब्रह्मस्वरूपमेव प्रतिपाद्यम् इति यदा निश्चितं समन्वयश्च अवगम्यते। एकं वाक्यं स्वीकुर्मश्चेत् तत्र ब्रह्मस्वरूपं प्रतिपाद्यते दृश्यते।
परितः विद्यमानानि वाक्यान्यपि तदनुगुणतया दृश्यन्ते। एवं स्थिते समन्वये अवगम्यमाने अर्थान्तरकल्पना न युक्ता। किमपि कर्मसम्बन्धिदेवता अत्र उच्यते इति तु कल्पनं नैव युक्तम्। कुतः श्रुतहानिः अश्रुतकल्पना च स्यात्। न च तेषां कर्तृस्वरूपप्रतिपादनपरता अवसीयते। पश्यतु, पूर्वपक्षिणा उक्तं कर्मसम्बन्धी शरीरातिरिक्तः आत्मा अत्र प्रतिपाद्यते इति। अत्र एकं स्वीकर्तव्यं, शरीरातिरिक्तः आत्मा विशेषेण वेदान्तशास्त्रे प्रतिपाद्यते, तत् सम्यगेव। परन्तु कर्मसम्बन्धी आत्मा प्रतिपाद्यते इति अयुक्तं। कुतः कर्मसम्बन्धी आत्मा चेत् कर्मकर्तृत्वेन खलु प्रतिपादनीयः। अत्र किं भवति, कर्तृत्वभोक्तृत्वादि शून्यं शुद्धम् आत्मतत्त्वं वेदान्तेषु प्रतिपाद्यते। तत् कर्मविरोधि। अनुपयुक्तत्वात् अधिकार विरोधाच्च इत्युक्तं। न हि अशनायाद्यतीतम् अपेतब्रह्मक्षत्रादिभेदम् आत्मतत्त्वम् अधिकारे अपेक्षते, अनुपयोगात् अधिकारविरोधाच्च इत्युक्तम् अध्यासभाष्ये। अकर्तृ अभोक्तृ आत्मस्वरूपम् अवगतं चेत् ततः परं कर्मणि अधिकारे एव न भवति। तर्हि तादृशम् आत्मस्वरूपम् अत्र प्रतिपाद्यते किल। एतादृशं प्रतिपादनं कर्माङ्गभूतस्य आत्मनः प्रतिपादनम् इति वक्तुं शक्यते वा? न शक्यते। ईशावास्यादयो मन्त्राः न कर्मसु विनियुक्ताः, कर्मस्व अविनियुक्ताः। अकर्मशेषस्य आत्मनः प्रतिपादनात् इति अस्ति किल। अकर्मशेषस्य किं भो? अकर्मशेषस्य आत्मनः याथात्म्यप्रतिपादकत्वात्। कर्माङ्गभूतम् आत्मतत्त्वं सम्यक्, कर्माङ्गभूतम् आत्मतत्त्वं प्रतिपादनीयं चेत् कथं प्रतिपादनीयं? कर्तृत्वभोक्तृत्वादिविशिष्टरूपेण प्रतिपादनीयं। तत् प्रतिपाद्यते, परन्तु तात्पर्येण न प्रतिपाद्यते। कर्तृत्वविशिष्ट आत्मस्वरूपप्रतिपादनं नाम कथं भवति इत्युक्ते, त्वया क्रियते यत् क्रियते तस्य फलं तवैव भविष्यति, एवं रूपेण आत्मा प्रतिपादनीयः। शरीरातिरिक्तः आत्मा वर्तते, एतस्मिन् शरीरे नष्टे सत्यपि त्वया कृतानां कर्मणां फलं तवैव आगमिष्यति, एवं रूपेण प्रतिपादनीयं। तदपि प्रतिपाद्यते अत्र, परन्तु तत् तात्पर्येण न प्रतिपाद्यते। तात्पर्येण किं प्रतिपाद्यते इत्युक्ते, कर्तृत्वादिशून्यमेव आत्मतत्त्वं प्रतिपाद्यते, तच्च कर्माङ्गभूतं न। जातं वा? समापयामः कुत्रचित्। न च तेषां कर्तृस्वरूपप्रतिपादनपरता अवसीयते, तत् केन कं पश्येत् इत्यादि क्रियाकारकफलनिराकरणश्रुतेः। यत्र त्वस्य सर्वम् आत्मैवाभूत् तत् केन कं पश्येत्। कः केन कं पश्येत्? कः केन कं पश्येत्? कः इति कर्तृनिषेधः, केन इति करणनिषेधः, कम् इति विषयनिषेधः। एवञ्च व्यवहारविलोप एव उच्यते। एवं क्रियाकारकफलनिषेधः, क्रियाकारकफलनिषेधः निराकरणश्रुतेः। न च परिनिष्ठितवस्तुस्वरूपत्वे अपि प्रत्यक्षादिविषयत्वं ब्रह्मणः। ब्रह्म परिनिष्ठितं वस्तु, तर्हि प्रत्यक्षादिना अवगन्तुं शक्यते इति भवता उक्तं, परन्तु एवं व्याप्तिर्नास्ति भोः। यद्यत् परिनिष्ठितं वस्तु तत् प्रत्यक्षादिना अवश्यं विषयीक्रियते एव इति नास्ति। प्रत्यक्षेण विषयीकर्तव्यं चेत् रूपादिकम् अपेक्षते, अनुमानेन विषयीकर्तव्यं चेत् तादृशे स्वरूपे तद्ग्राहकव्याप्तिरपेक्षते। एतत् सर्वं विना प्रत्यक्षेण वा अनुमानेन वा तत् बोधयितुं न शक्यते। तत्त्वमसि इति ब्रह्मात्मभावस्य शास्त्रम् अन्तरेण अनवगम्यमानत्वात्। शास्त्रं विना, वेदान्तवाक्यं विना जीवब्रह्म ऐक्यम् ऊहितुं शक्यते वा? अनुमानेन नैव शक्यते। किञ्चित् पठामः वा? यत्तु हेयोपादेयरहितत्वाद् उपदेशानर्थक्यमिति नैष दोषः। हेयोपादेय शून्य ब्रह्मात्मता अवगमादेव सर्वक्लेशप्रहाणात् पुरुषार्थसिद्धेः। हेयोपादेयरहितं वस्तु
हेयत्व उपादेयत्वरहितं वस्तु हेयत्वमपि नास्ति उपादेयत्वमपि नास्ति तादृशं वस्तु प्रतिपाद्यते चेत् किं प्रयोजनं क्रियाविधिशेषत्वं विना हेयोपादेयरहितस्य वस्तुनः प्रतिपादनं किमर्थम् इति पृष्टं किल अत्र प्रयोजनं भवति सर्वक्लेशप्रहाणात् पुरुषार्थसिद्धेः आत्मैकत्वं ब्रह्मात्मैव एकत्वं यदा अवगतं तदा संसार एव निवर्तते इति प्रयोजनम् उच्यते किल एवञ्च तत्रापि संकोचः कर्तव्यः इति यत्र वस्तुस्वरूपज्ञानेनैव फलं दृश्यते तत्र वस्तुस्वरूपप्रतिपादनमात्रम् अपि सार्थकं भवति यथा मानान्तरेण अगम्यं चेत् इत्येतावन्मात्रं न मानान्तरेण अगम्यम् इत्येतावन्मात्रं न फलम् अपेक्षते इत्येव वस्तुस्वरूपप्रतिपादनस्य फलम् अपेक्षते निष्फलत्वे सति उपेक्ष्यते तावदेव अत्र सफलत्वमेव वर्तते इति यथा पश्यतु मानान्तरविचारो मास्तु यथा उदाहरणं वदामि लोके रज्जौ सर्पभ्रमो जातः यः सर्पभ्रान्त्या भयचकितः अस्ति तत्सकाशे गत्वा रज्जुरेवेयम् इति प्रतिपादनं क्रियते तेन किं भवति तस्य रज्जुस्वरूपज्ञानं भवति तावता इतः परं किमपि कर्तव्यम् इति उच्यते वा परन्तु इदम् अयम् उपदेशः सार्थकः यः रज्जुस्वरूपं रज्जुत्वेन अज्ञात्वा अन्यथा ज्ञात्वा भयकम्पादिकम् अनुभवति तत्सकाशे रज्जुस्वरूपमेव मया प्रतिपादितम् अस्य स्वरूपम् इदं स्वरूपप्रतिपादनम् इदं व्यर्थं वा न व्यर्थम् अत्र हेयम् इति वा उपादेयम् इति वा किमपि नोच्यते तद् हेयम् इत्यपि नोच्यते उपादेयम् इत्यपि नोच्यते अध्याहारेपि प्रमाणं नास्ति प्राभाकरवत् तं पश्य इत्याद्या ये सर्वम् अनावश्यकं तत् उपदेशश्रवणमात्रेण वस्तुतत्त्वे अवगते भयकम्पादिनिवृत्तिः यदि भवति तर्हि तत् सार्थकम् उपदेशः सार्थकः तस्मात् हेयोपादेयशून्यब्रह्मात्मता अवगमादेव पुरुषार्थसिद्धेः वेदान्ताः ब्रह्मस्वरूपं कथं प्रतिपादयन्ति इत्युक्ते इदमपि उक्त्वा प्रतिपादयन्ति ब्रह्मस्वरूपम् ईदृशं वर्तते तदेव तव आत्मनः स्वरूपं तन्न ज्ञायते इति कृत्वा एव अविद्यावशात् अयं सर्वोपि संसारः आत्मनि अध्यस्थो वर्तते तद्वशादेव तव सर्वोपि क्लेशः अनुभूयमानः वर्तते एतादृशे ब्रह्मस्वरूपे अवगते अविद्यानिवृत्तौ संसारनिवृत्त्या सर्वक्लेश प्रहाणं भवति एवं किल वेदान्ताः उपदिशन्ति तस्मात् यथा रज्जुस्वरूपोपदेशः वस्तुगत्या रज्जुरेवेयं तत् त्वया न ज्ञायते अत एव त्वं भयचकितः असि तदवगच्छ तेन तव भयं निवर्तते अयम् उपदेशः सार्थको भवति अत्र किं कर्तव्यम् उक्तं किमपि कर्तव्यं नोच्यते स्वरूपं यथावत् प्रतिपाद्यते एवञ्च यत्र स्वरूप अज्ञानकृतः क्लेशः अवगच्छ इति वक्तव्यं न उपदेशरीतिः तावदेव अवगच्छ इति विधिर्न अवगमनानुकूलप्रमाणव्यापारे प्रयत्नं कुरु इति प्रमाणव्यापारः विधीयते कदाचित् समीपं गत्वा पश्य इति उच्यते खलु तत्र रज्जुरेव इति अज्ञात्वा सर्प इति भयेन समीपे गन्तुमपि भयचकितः तत्र तिष्ठति भयेन उद्विग्नः भयचकितः नाम उद्विग्नः भयकाले कश्चन क्लेशः अनुभूयते खलु तस्य क्लेशस्य नाम तावदेव तदेव तेन अभिनय प्रदर्शितं तर्हि तत्र उपदेशः क्रियते किल तद्वत् तस्मात् अत्र किञ्चित् कर्तव्योपदेशो नास्ति परिनिष्ठ अस्तु अस्तु मया तत्र तदपि उदाहरणं न रज्जुरेवेयम् इति अयम् उपदेशः मम उदाहरणं रज्जुरेवेयम् इति उपदेशः एव उदाहरणम् इदं वस्तुस्वरूपप्रतिपादनं किल वस्तुस्वरूपप्रतिपादनम् अनेन फलं भवति वा भवति तद्वदेव अत्रापि यत्र वस्तुस्वरूप अज्ञानकृत एव क्लेशः तत्र वस्तुस्वरूपप्रतिपादनं
सार्थकं भवति क्रियासम्बन्धं विनापि। अत्र रज्जुस्वरूपं ज्ञात्वा रज्जुस्वरूपज्ञानानन्तरं भयनिवृत्त्यर्थम् अन्यत् किमपि कर्तव्यमस्ति वा? रज्जुस्वरूपज्ञानानन्तरं भयं न निवृत्तं चेत् रज्जुस्वरूपं न ज्ञातम् इत्यर्थः। उपदेशेपि विश्वासो न जातः इत्यर्थः। उपदेशे विश्वासो न जातः, किं कुर्मः? भयं तथैव निवर्तते। विश्वासो जातश्चेत् तत्र प्रामाण्यबुद्ध्या तत् ज्ञानं भवति, साक्षात्कारो भवति। तत्र साक्षात्काराय प्रमाणव्यापारः अधिकः अपेक्ष्यते। प्रकाशनाय अत्र तु ब्रह्मस्वरूपं स्वप्रकाशं वर्तते, अविद्यानिवृत्तिमात्रं पर्याप्तम्। अस्तु। एवञ्च एतेन किं निर्णीतं? हेयोपादेय शून्यस्यापि हेयोपादेय ब्रह्मात्मता हेयोपादेय शून्या या ब्रह्मात्मता। हेयोपादेय इति भावप्रधाननिर्देशः। हेयत्व उपादेयत्व शून्यं, हेयत्वमपि नास्ति उपादेयत्वमपि नास्ति, तादृशं यत् ब्रह्मात्मत्वं, तादृशी या ब्रह्मात्मता, तस्याः अवगमादेव सर्वक्लेशप्रहाणात् पुरुषार्थसिद्धेः। ओम शन्नो मित्रः शं वरुणः शन्नो भवत्वर्यः।